గోవింద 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 గోవింద. सत्यम ओं दत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् देवो मा भोज्योतिरसामृतं ब्रह्मभूर्भुवस्वरम् अस्यां स्वदो नारायणस्य श्रियः पदे पुरुषोत्तमस्य श्रीभूनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिधिपरिस्नाय सर्वावनुक्ततन्त्रपशुद्धतं शान्तत्थं सह पुण्यावाचकर्मकरिष्ये ओं धारा सप्तशिषमांशेषु सरस्वरिभूर्देषु अपोभिरण्णन् प्रतिपादेशे घृणां दत्तागं स्वर्गं शर्मा इदमापस्वा शुद्धमा शांता शांतमा शुभा शुद्धमा पोदा पोदमा पुण्या पुण्यतमा मेध्या मेध्यतमा मुदाम दरसाः पोदा ब्रह्म पवित्रेण पोदा सूर्य सरस्वती आपो वायुदकं सर्वं विश्वाभूतान्यापः प्राणवापः पशवापो नमापो सम्राडापो विराडापो स्वराडापो छन्दागुष्यापो ज्योतिगुष्यापो यजुगुष्यापो सत्यमापः सर्वा देवतापो भूर्भुवः स्वरापो अस्मिन् कुम्भे गङ्गासरित्रमावाहयामि एतेषु संवरणे सहस्रं यज्ञाः पाजाविदाः पुत्रा तेभ्यो नन्द्रस्वतात् विष्णुरश्वे देवामुञ्चिन्तमत स्वस्य अस्मिन् कुम्भे वर्णमावाहयामि प्रेयसमावाहयामि रक्ताम्बरमावाहयामि हरस्फुटमावाहयामि करगे पाञ्चभूतिमावाहयामि पुष्पे फलमावाहयामि गन्धे बुद्धिमावाहयामि धूपे बृहस्पतिमावाहयामि दीपे श्रीमावाहयामि अक्षते काश्यपमावाहयामि तण्डुलेरमावाहयामि सर्वतीर्थलाय नमः वर्णानो वर्णस्येदमासनं वर्णाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनीयं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि सर्वतीर्थजलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायिना करिष्यमानुसक्रमणा निर्विघ्नेन समाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसंयुतं ज्यापतिं शृङ्गेतं सुपुष्परथवाहनं पूर्वाषाढोद्भवं देवं दक्षिणामुखमच्चेत् आग्नेयस्माद्दामेत्वाश्चेदातमेतोत्सम्भव वैराजन्ते सुतनिदत्तां प्रेष्यामि दिशाभुधानामनादिः यामे स्थान् दन्दान् ददातु ओं भूः पद्माकारण्डले विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्पत्नीं सूत्रवतीमावाहयामि वामेज्यामावाहयामि तत्पत्नीस्य विश्वक्सेनस्येदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनीं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणा तस्मान् ज्ञानुपासेत कर्मणान् विज्ञान्ते आरम्भे कर्मणान् पुष्टे विज्ञानान् समाप्य च कुर्यात् सपरिवारस्य भगत्
विशक्षेन च पूजनं भगवद्भिरनुज्ञातः पुण्यः पुण्याहं वाचयिष्ये ओं वाच्यतां सुपुण्याहं करोमि कुरुष्व तस्तप्रोक्षतम् अस्तु प्रजापतिप्रियतां प्रियतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा इदेह शुभानि वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा इदेह शुभानि वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा इदेह शुभानि वर्धन्तां शुभानि ओं मतो देवाः वन्तु न तो विष्णुर्चक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्चक्रमे त्रयधानदेवतं समूढमस्तवागं सरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि वसुदेतो आवृतानि वसुसे इन्द्रस्य यज्ञसखा तद्विष्णोः परमं पदकं सदा पश्यन्तु सूर्यः दिवि वचक्षराजुतं तद्विप्रासो वन्यवाजार्ध्रुवागं दत्सविन्दते विष्णोर्जत्परमं पदं द्रविणोदा द्रविणशस्त्रस्य द्रविणोदा सरसप्रंसते द्रविणोदा वीरवति विषण्णो द्रविणोधारा आसते दीर्घमायुः सविता पश्चाता सविता पुरस्ता सवितोत्तराता सविता धराता आदि सवितान स्तोत्र सर्वदा आदिकं सवितानो रासतां दीर्घमायुः यत्पुण्यं नक्षत्रं तद्भट्करुतो भविष्यं यदा वै सूर्यविदेति अथ नक्षत्रं नैति यावत् तत्र सूर्यो गच्छेति यत्तदिहन्यं पश्येति तावत् कुरुत्यत्कारी स्यात् पुण्याः यवकुरुते ओं भूति पुरोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिल परिस्नाय श्रोवणतन्त्रपरिशुद्धतं शान्तत्वं स पुण्यावाचिन पुण्यां भ्रन्तोः भ्रन्तु पुण्यां कर्मणोऽस्तु कर्मणा पुण्यां भ्रन्तोः भ्रन्तु पुण्यां कर्मणोऽस्तु कर्मणा पुण्यां भ्रन्तोः भ्रन्तु पुण्यां कर्मणोऽस्तु स्वस्तिनीन्द्रोर्धस्वा स्वस्तिनः पूषा श्वेदाः स्वस्तिनस्ताक्षरिष्णेमि स्वस्तिनः बृहस्पति ददातु ओं भूवति पुरोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिल परिस्नाय श्रोवणतन्त्रपरिशुद्धतं शान्तत्वं स पुण्यावाचकर्मणि स्वस्तिं भ्रन्तोः भ्रन्तु कर्मणे स्वस्ति कर्मण स्वस्तिं भ्रन्तोः भ्रन्तु कर्मणे स्वस्ति कर्मण स्वस्तिं भ्रन्तोः भ्रन्तु कर्मणे स्वस्ति रुद्ध्यास्मव्यै नमसां सद्यां त्रं देवमित्रधेय नोऽस्तु अनुराधान् हविषा वृद्धयन्तः शतञ्जीवें सदस्वीराः ओं भूः श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपदिस्नाय श्रुववृततन्त्रपरिशुद्धतं शान्तत्वं स पुण्यावाचकर्मणि वृद्धिं भ्रन्तोः भ्रन्तु कर्मरुद्धतां कर्मण वृद्धिं भ्रन्तोः भ्रन्तु कर्मरुद्धतां कर्मण वृद्धिं भ्रन्तोः भ्रन्तु कर्मरुद्धतां वृद्धि समृद्धि पुण्या समृद्धि आपोहिष्टामय भोस्तान ऊर्जेदातनां हेरणाय चक्षुषे योपस्पदमार्धस्तस्य भार्यतेन उषतीरिव मातरः तस्मारङ्गमावो शिक्ष्याय जन्मधा आपो जनयथा जनः हिरण्यवर्णासृजः पावकायास जातः कस्य वोजाः सुन्द्रः अग्निया गर्भन्धद्रे विरूपास्तान् आपसगुस्य न भवन्तु पवमानस्वर्जनः पवित्रेण विजषणिः यः पोता सपनात्मा पुनन्तमादेव जनाः पुनन्तमनवोधिया पुनन्त विश्वायवः जातवेदः पवित्रवते पवित्रेण पुनाहिमा येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तमां प्राजापत्यं पवित्रं यतोऽद्यां गम्भीरण्मयं तेन ब्रह्मविदा वयं पोतं ब्रह्म पुनीमहे इन्द्रस्सुनिति सहमा पुनातु सोमस्वस्यावरणसमीच्या यमो राजाः प्रवणाभिः पुनात्मा जातवेदां मोर्जयन्त्वा पुनातु तच्छयोरावृणीमहे गातं यज्ञाय गातं यज्ञमदे दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातुभेषजं षण्णो सद्यपदे षण्चतुष्पदे ओं शान्तिः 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 प्राचान्ति देवार्तिजो मार्जयन्तां दक्षिणायां दिश्मासाः पितरां मार्जयन्तां प्रदीच्यां दिशिगृहाः पशुवा मार्जयन्ताम् उदीच्यां दिशा भोषदेव वनस्पतिः मार्जयन्ताम् ऊर्ध्वायाम् इति यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्ताम् अथो धराधरे नागेभ्यः मार्जयन्ताम् अनोरणीयान् महतो महीयान् आत्मा गुहायामितोऽस्यन्तोः समकृतं पश्यति वीतशोको धातुः प्रसादान् महिमानमीशं सप्तः प्राणाः प्रोन् सप्ताः सप्ताश्च समितः सप्त जिह्वाः सप्त इमे लोकाये चरन्ति प्राणा गुहास्यां निधाः सप्त सप्त अतः समुद्राग्रे सर्वेत्सान्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयो रसाश्चतेनेषु भूततिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां सेनो गृध्रानागस्वैदर्वणानागस्वामः पवित्र मत्येतिरे भन्ने अजामेकां लोहितशुक्लकृष्णां बह्वी प्रजां जनयन्तीगुं स्वरूपाम् अजोह्येको जमानो निषेधे जहात्येनां भुक्तभोगामजोऽन्यः वरुणान्माय सक्सेनान्मः पुनः पाद्याचं समर्पयामि वरुणान्मय सक्सेनान्मय दाभासा गुरोवारं निवेदयामि ताम्बूलं समर्पयामि शोभनार्थं क्षेमाय पुनरागमनाय च
स्वामिनः वैवाहिकोत्सवं कर्म अङ्गं प्रतिसर देवतापूजां च करिष्ये ॐ षण्णो निधत्तान्तं सौर्यार्तां स्वयंभुरग्रें तें तायां नागराजमावाहयामि सहस्रेशमावाहयामि शेषमावाहयामि अनन्तमावाहयामि त्रिसरदेवताभ्यो नमः इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनीं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि हरि ओम स्वस्ति नः विमीदां विश्वनाभगः स्वस्ति देवीर्नर्वणः स्वस्ति पूषां सरोदातनः स्वस्ति द्यावाः पृथिवी सचेतना स्वस्ति वायुं बभ्रवामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्ति आदित्यासोः भवन्तनः विश्वे देवानोः अद्य स्वस्ति वैश्वानरो वसरग्निः स्वस्ति देवा अवन्त्रिभुवः स्वस्ति नः रुद्रः पात्वं वसः स्वस्ति मित्रावरणा स्वस्ति वत्थे रेवती स्वस्ति न इन्द्रश्च अग्निश्च स्वस्ति नः ऐते कृधि स्वस्ति बन्धामनुजरेम सूर्या चन्द्रमसा आमिव पुनर्थदता घ्नदा जानता सङ्गमे महि स्वस्तेऽनन्तार्क्षमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरघ्नमिन्द्रासकं समत्सु बृहद्यसो नावामि वारुहेम अम्हों च माङ्गिरा सञ्जयञ्च स्वस्त्यात्रेयं मनसा चतार्क्षं प्रेतपानिशरणं प्रपद्ये स्वस्वं बाधे शुभयन्नोऽस्तु शुभगं शुभम् पुरयेतनः स्वस्ति धावयङ्करः विष्णुत्वां रक्षतु जगदोर्ध्वन्दनः पूर्वगं शक्त्यदक्षिणं परङ्गजोति चेर्नन्दगोतस्तात् वासुगिरन्तरे सुजरेस्त्राः विघ्नो विघ्नायीशो प्रसादातिन्द्रो भयात् दुःखात् यमो वरुणो विक्रमात् कुबेरो त्वक्षार्थिः सर्वाभ्यवनाभ्य सम्यक् समनसः सर्वे रक्षन्तु
तस्तदा बृहस्पतिर्वत्रः मृतोऽसि विषेन्द्रः परयेतनस्तस्तदा भयङ्करः श्रिये जातश्रिया निर्याय श्रियम्बयो चरद्रभ्यो ददाति श्रियम्बसानामृतत्तमायन् भवन्ति सत्यास्तमिदां दद्रौ श्रीदेव्यैन्मः रक्षामृतमुहूर्तमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु विषस्पतिर्वत्रहांसि वृषेन्द्रः पुरयेतनस्तस्यदा भयङ्करः मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मणः भूदेव्यै नमः रक्षामृतमुहूर्तमुहूर्तोऽस्ति भवन्तो महान्तु न गृह्णन्तु सुमुहूर्तोऽस्तु स्वस्तिदा विषस्पतिर्वत्रः मृतोऽसि वृषेन्द्रः पुरयेतनस्तस्यदा भयङ्करः विष्णुर्मां रक्षतु चक्रदोर्ध्वं धनुः पूर्वकं शक्तिर्दक्षिणं परङ्गदोति चेर्नन्दगोतस्तात् वासुकिरन्तरे सुधरेस्त्राः विघ्नो विघ्नायीशो प्रसादादिन्द्रो भयात् दुःखात् यमो वरुणो विक्रमात् कुबेरोत्पक्षयाति सर्वाभ्य ऊनाभ्यः सम्यक् मनसः सर्वे रक्षन्तु ओम भूवतिपुराक्षंष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गम् आहारहोमकर्म करिष्ये ओम यतोन्विन्द्रं स्वाहां शुद्धं शुद्धेन साम्ना शुद्धैरुक्तैर्वाह रुद्धांशं शुद्धाशीर्वान्मुक्तु मयि देवा द्रविणमाजन्तां मय्याशिरस्तमयि देवभूति देव्या होतारं सन्तु पूर्वेरिष्टास्यां तन्मासुवीराः मस्यै जन्तुव्यान् हव्यागूतसत्यामन स्वामी अस्तु येनो मानिगाहं कथमर्चनाहं विश्वे देवासु अधिवोचदामि उत्पन्यमानमस्यां वेद्यां पाप्मानमजमानस्सन्तु शिवानस्सन्तु प्रदेशस्य सन्ना माता पृथ्वी त्वगसादा जातवेद भुवनस्थिरेतमसर्जनिषदेः अग्निमश्वत्थाधव्यवागं समीगर्भार्जने अन्व्यामि अभूः गुदः प्रतीको गुदयो निरग्नि गुदः समिद्धो गुदमस्यान्नं गुदः पुषस्त्वा सता वहन्ति गुदं भवन् क्षिजायक्षदेवान् आयुर्दाहाग्न्यविशोषाण गुदः प्रतीको गुदयो निरधि गुदं कीर्तामाचार्गव्यं पितृपुत्र विरक्षदादिमम् उपावरोहजातवेदः पुनस्तन् देवेभ्यो हव्यं वहन प्रजानन् आयुःप्रयागमृमस्मासे स्रवतीति अनोद्रोणीम् ऐतेन मन्यस्वा अनुमतेन मन्यस्वा सरस्तेन मन्यस्वा देवस्य तपस्वा तत्सवितर्वरेहिण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ब्रह्मज्ञानं पदं प्रसाद श्रीमत्सृजा वैनावः कबुद्ध्यापमासविष्टासस्योन्मतशिवः ओं भू ब्रह्माण्डमावाहयामि ओं भू प्रजापतिमावाहयामि ओं स्वपितामहमावाहयामि ओं भूर्भुवस्व हिरण्यगर्भमावाहयामि ब्रह्मणेन मेदमासुं सोमोऽध्ययनं सोमरन्तमान् सोमो विवरं कर्मणि दातु साधन्यं त्यगं सभयं पितृश्रवणमेधा तस्मै ओं भू सोममावाहयामि ओं भूर्ज्ञाङ्गमावाहयामि ओं स्व इन्दुमावाहयामि ओं भूर्भुवस्व चन्द्रमावाहयामि सोमान्वस्येदमासं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावत्यर्थनाः सृष्टियजमानोऽस्तु सप्तर्षीणां सुतामित्रलोकस्तत्रयं यज्ञमजमानदेहि ओं प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावत्यर्थनाः सृष्टियजमानोऽस्तु सप्तर्षीणां सुतामित्रलोकस्तत्रयं यज्ञमजमानदेहि ओं प्रोक्ष पवित्रेः स्तो वैष्णव्यस्तो यज्ञेः स्तो वायुभूतेस्तो यज्ञर्मणसा भूतेस्तो यज्ञस्य पावनेस्तः परस्य पवित्रेः स्तो वैष्णव्यो देवसवितपसपनात्वचिद्रेण पवित्रेण वसो सूर्यसरस्मिः विष्णवे नमः विष्णोस्तु भोसि दक्षिणता विष्णोस्तु भोसि पश्चिमस्तु दत्तां देवेभ्यः विष्णोस्तु भोसि उत्तरतवदैः चेरिञ्जनं विष्णोस्तु भोसि कृदासि घृदासि ध्रुवासि तारणासि वानस्पत्यासि देवेभ्यः सुन्दस्व ब्रह्मण्णः प्रणेष्यामि यजमान् मातुमिच्छ प्रणयज्ञं देवतावर्ध्यतन्नागस्पृष्टे यजमानोऽस्तु सप्तर्षीणां सुतामित्रलोकस्तत्रयं यज्ञं यजमानच्छिदेहि ओं प्रणय सोमपः प्रणेष्यामि यजमान् मातुमिच्छ प्रणयज्ञं देवतावर्ध्यतन्नागस्पृष्टे यजमानोऽस्तु सप्तर्षीणां सुतामित्रलोकस्तत्रयं यज्ञं यजमानच्छिदेहि ओं प्रणय को वः प्रणयतु स वः प्रणयत्वापो देवी पुरागशास्त्रभूषं यजमानीञ्चतीः दक्षप्रदौ ब्राह्मण तीर्थेन प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोमावाहयामि अग्निमावाहयामि सोमावाहयामि अग्निसोमामावाहयामि
प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुतमावाहयामि रुद्रानावाहयामि अपस्पृश्य ओं श्रीविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनामावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षे सोमावाहयामि औपासनयज्ञमावाहयामि यज्ञेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यवाग्यै प्रजापतिष्ठनर्भामि इन्द्रायष्ठनर्भामि अग्नेयष्ठनर्भामि सोमायष्ठनर्भामि अग्नेयष्ठनर्भामि सोमायष्ठनर्भामि अग्निसोमाभ्याञ्जष्ठनर्भामि प्रजापतिष्ठनर्भामि ब्रह्मणेष्ठनर्भामि इन्द्रायष्ठनर्भामि वसुभ्याष्ठनर्भामि मरुद्भ्याष्ठनर्भामि रुद्रेभ्याष्ठनर्भामि अपस्पृश्य ओं श्रीविष्णवेष्ठनर्भामि मित्रायष्ठनर्भामि वरुणायष्ठनर्भामि आदित्येभ्याष्ठनर्भामि अशुभ्याष्ठनर्भामि पूष्णेष्ठनर्भामि कक्षायष्ठनर्भामि सोमायष्ठनर्भामि औपासनयज्ञाष्ठनर्भामि यज्ञदिश्वेभ्यो देवेभ्याष्ठनर्भामि सर्वदेवेभ्याष्ठनर्भामि आद्यन्त्रिप्रतिश्रयामि चरन्त्रिप्रतिश्रयामि अग्ने ज्योतिषी समित स्वाहा अमृतम स्वारणम से अंतर्दम रक्षंत अंतर्धारादयः प्रतिष्ठानक्ष प्रतिष्ठारादयः चिक्पतिस्थापना त्वच्छिद्रेण पवित्रेण सूर्यसरस्वती वाक्पतिस्थापना त्वच्छिद्रेण पवित्रेण सूर्यसरस्वती अक्षताम् आज्यां चरुभिः इंद्राय नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्ने नमः जातवेसे नमः सोसे नमः विरप्रसे नमः पंक्तिरासे नमः विसर्पिणे नमः अग्निपुरुषाय नमः ऐतेन मन्यस्वा अनुमतेन मन्यस्वा सरस्तेन मन्यस्वा देवतपसुवा षष्टिसहस्राणि समक्षमद्भुतमानया अयन्तीत्मा आत्मा जातवेदस्येनेतस्सवतेजास्मान् प्रजापशुब्रह्मोत्सेन अन्नाद्येन समेधिया अस्मिन् औपासने अग्निकुण्डे ब्रह्मन् सोमं आदास्ते आधस्वा समेधे स्वाहा वायुव्यादाग्नेयान्तं प्रजापते स्वाहा निरुत्यादिशानान्तं इन्द्राय स्वाहा अग्ने स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा वसुभ्यः स्वाहा मरुद्भ्यः स्वाहा रुद्रेभ्यः स्वाहा अपस्पृश्य ओं श्री विष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्यः स्वाहा अश्विभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदे सोमाय स्वाहा औपासनयज्ञाय स्वाहा यज्ञेश्वेभ्यो देवेभ्यः स्वाहा सर्वदेवेभ्यः स्वाहा द्रव्याभिहार्या चमसावित्र्याग्रहक्ता व्यातिर्ज्योति ओं भू स्वाहा ओं भो स्वाहा ओं स्वस्वाहा ओं भूर्भुवः स्वस्वाहा ऐते नमग्रस्थाः अनुमते नमग्रस्थाः सरस्ते नमग्रस्थाः देवसवितः प्रासावीः ओं भूवद्भुरक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् आघारहोमान्ते स्वरमन्त्रविपर्यात नुनात्तप्रायश्चितार्थम् अतो देवायति वैष्णवं होष्ये ऐतेन मनस्वा अनुमतेन मनस्वा सरस्तेन मनस्वा देवसवितः प्रसुवा ओं मतो देवा अवन्तुनत विष्णुचक्रमे पृथिव्या सप्तधाम विस्वाहा इदं विष्णुर्चक्रमे त्रेधान देवदं समूढमस्वागुंसरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्मान् धारयन् स्वाहा विष्णोः कर्माणि वसुदेतो वृदानि वस्वसे इन्द्रस्य यज्ञसखा स्वाहा तद्विष्णोः परमं पदं सदा पश्यन् सूर्यः दिवि वचक्षुरादग् स्वाहा तद्विप्रासो वन्यमोजार्ध्रवागं तत्सविन्दते विष्णोर्यत्परमं पदग् स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं स्वस्वाहा ओं भूर्भुवः स्वस्वाहा ऐते नमग्रस्थाः अनुमते नमग्रस्थाः सरस्ते नमग्रस्थाः देवसवितः प्रासावीः మీ ఇద్దరి విభవాలు మేము చూడవలదా ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా మీ ఇద్దరి విభవాలు మేము చూడవలదా ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా తలము
తలమోచి ఎవ్వరైనా తమవారైనా వారిని పిలువక తాము తామే పెండ్లాడేరా. తలమోచి ఎవ్వరైనా తమవారైనా వారిని పిలువక తాము తామే పెండ్లాడేరా. అలరి శ్రీ వెంకటేశ ఆడకు మము రప్పించి వలసినట్టు గరుడ ధ్వజమెత్తవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత సేయవయ్యా. చెంది ఊడిగపు వారు సేవ సేయకెవ్వరైనా అందముగా ఏగు పెండికి అంగవించేరా. చెంది ఊడిగపు వారు సేవ సేయకెవ్వరైనా అందముగా ఏగు పెండికి అంగవించేరా. అందపు శ్రీ వెంకటేశ ఆడకు మమ్ము రప్పించి విందులతో నిట్టే తిరువీధులేగవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత సేయవయ్యా. పేరుకొని తమ వద్ద బేరటాండ్లు పొడగాను సారెకు పెండ్లాడకున్న సంతసమౌనా. పేరుకొని తమ వద్ద బేరటాండ్లు పొడగాను సారెకు పెండ్లాడకున్న సంతసమౌనా. ఈ రీతి శ్రీ వెంకటేశ ఇద్దరు మము రప్పించి ఆరితేరి పువ్వములు అవధరించరయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత సేయవయ్యా. మీ ఇద్దరి విభవాలు మేము చూడవలదా, ఈ ఎడమము మన్నించి ఇంత సేయవయ్యా. తృప్తిమానందం తస్యాగ్నే భాజయో మాః మోదః ప్రమోద ఆనందః ముష్కయోర్నిదశ్రుతః. సుమంగళీర్యం మధురిమాగం సమేత పశ్యత సౌభాగ్యమైత్రై తత్వాయాధాస్తం ప్రేతన. ఇమాన్ త్వమింద్రమేఢస్వ పుత్రాం శుభాంకురు. దశాస్యాం పుత్రానాథే పతిమేకాదశంకృతి. घृणाहि घृतवती सवितराधिपत्यै पयस्व धीरन्तिराजानोऽस्तु. ध्रुवादिशां विष्णुपत्निघोरास्येषानासादोजा मनोता. बृहस्पतिर्मातरिस्रोतवायुस्सन्धवानावाता. अधिनो गृह्णन्तु इष्टं वो दिवो वरुणः पृथिव्या शेषाना जगतो विष्णुपत्नी. श्रौतस्मार्तादिकं कर्म निखिलं येन सूत्रदम् तस्मै समस्त वेदार्थ विदे विघनसे नमः. श्रुतिस्मृतिनिधि पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तिरकं शुद्धं वन्दे श्रीविघ्नोर्नवम्. अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्या परिविधशक्त्या भ्रियमाणस्य महाजलौघस्य मध्ये परिभ्रमणानाम् अनेककोटिब्रह्माण्डानां एकतमे पृथिव्यप्तेजो वायुवाकाशाहङ्कार महदव्यक्ताख्य सप्तावरुणेरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह कूर्मानन्दाष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सतल नितल प्रतल महातल सातल तलातल सप्तपादालाख्य सप्तलोकानाम् ऊर्ध्वभागे भूलोक भुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षड्लोकानाम् अधोभागे महानारायमाणस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्याष्टदिग्दण्ड शुण्डादण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती
यशोवतीत्यष्टदेवपरी विराजते इंद्राग्नियमनिर्वर्णवायुकुबेरीशानाख्य अष्टलोकपालकपरिपालिते लोकालोकचलवलयिते लवणेक्षुसुरासर्पितधिक्षीरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षकुशक्रौञ्च सागसान्मणि पुष्कराकाक्ष सप्तद्वीपद्वीपते माहेन्द्रमलय सस्यसुक्तमद्रक्तमद्विन्द्यवर्यात्राख्य सप्तकुलपर्वत विराजते भारत किंपुरुषहारीलावृतभद्राश्वकेतु कमालकरमणक कुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोरुहाकार 50 कोटि योजना विस्तीर्ण भूमंडले लक्षयोजन विस्तीर्ण जम्बोद्वीपे दंडकारण्ये प्रजापति क्षेत्रे कर्मभूमौ अवंति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्रीरंगस्रोत्रदेशे महानद्योर्मध्यप्रदेशे आदिवराह क्षेत्रे सकल देवता सन्निधौ सकल जगत्त्रष्टुः परार्थद्वय जीविनोः ब्राह्मणे द्वितीयपरार्थे प्रथमवर्षे प्रथमे हणि द्वितीययामे त्रयोदश घटिका 40 घटिकासु गतासु तृतीय मुहूर्ते प्रथमः प्राणायामकाले पुरुहूत नामदेवेन्द्र समये प्रलयानंत श्वेतवराह ब्रह्म सावित्राख्य सप्तकल्पकानां मध्ये अप्तमे वैवस्वतोन्मन्तरे तत्रैकसप्तति महायुगानां तदुपरि 28 देशु तदुपरि 28तमे 28 सप्तशक्षाब्दे कृतयुगे याते 96 द्वादशशाब्दे त्रेतायुगे याते 64 अष्टलक्षाब्दे द्वापरयुगे याते 32 चातुर्लक्षाब्दे वर्तमाने कलियुगे विक्रमार्क शालिवाहन विजयाभिनन्दनागार्जुनभूवाख्य षट्शकानां मध्ये तृतीये शालिवाहनसके अस्मिन् देशे वर्तमाने व्यावहारिकाम् आदिवराह क्षेत्रे सकल देवता सन्निधौ सकल जगत्त्रष्टुः परार्थद्वयजीविनो ब्राह्मणे द्वितीयपरार्थे मम अनेक जन्मसु इह जन्मनि च एतक्षणपर्यन्तं बाल्ययौवन कौमार वार्धिकेषु रहस्य प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुर्दक्षयार्थं दशपूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहितधामा संघातपकालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यो उत्तरेश्वरमण्डलपर्यन्तं कृतराशीर्वसहस्रावसाने एकैक एवापग्रहणक्रमेण सर्वराष्ट्रपग्रहणसंहितकाले श्रीहरिलोके निवाससिद्ध्यर्थं त्रिगुणीकृत अग्निष्ठोमात्राप्त आप्तोर्जामशान्तवनवाजपेय पौण्डरीकाश्वमेधादि शतकृत पुण्यफलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विध मोक्षफलसिद्ध्यर्थं परव्युः अन्तर्याम्यर्चावतारस्वरूपमयैः भृग्वादिभिर्मन्वादिभिर्दिव्यवशिष्टादिवृत्तगृह कन्यादानकल्पोक्त कन्यादानमहादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेककोटि ब्रह्मांड नायकस्य अनंत कल्याण गुणगण गांभीर्यस्य दिव्यमंगल विग्रहस्य शंखचक्र गदा पद्मांकित कोटि सूर्य प्रकाशकस्य श्रीमतो वैकुंठ नायकस्य श्रीमद्वैखानस आगमोक्त प्रकारेण आंगीरस बारहस्पत्य भारद्वाज त्रयार्षे प्रवरान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह अंतर्यामी अच्छावतार रूपस्य श्री महाविष्णोः परवासुदेव परब्रह्मणोर्नप्त्रे आंगीरस भारस्पत्य भारद्वाज त्रयार्षे प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थितिकारणभूतस्य श्री महाविष्णोः परवासुदेव शर्मणः पौत्राय आंगीरस भारस्पत्य भारद्वाज त्रयार्षे प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृंभित पादारविन्दस्य श्री महाविष्णोः आदिनारायण शर्मणः पुत्राय आंगीरस भारस्पत्य भारद्वाज त्रयार्षे प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरण भूषिताय कौस्तुभालंकृताय दिव्य पीतांबरधराय निजावताराय स्वर्ण गरुडवाहनारूढ़ाय अचिंत्य दिव्याद्भुत नित्य यौवन स्वाभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासु जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराय।
ఋగ్యజస్సామధర్వణ సకల వేదాధ్యాయినీం భార్గవచ్చవనాప్నువా ఔర్వోదిల పంచార్షే ప్రవరాణిత భార్గవసగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగణ సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం అనంతగుణాత్యాం భృగో సంకల్పతనయాం భార్గవీం ఉత్తర ఫల్గుని నక్షత్రే కన్యా రాసు జాతాయాం శ్రీ శ్రీదేవి నామ్నీం ఇమాం కన్యాం వృణీద్వమే దాస్యామి ఋగ్యజస్సామధర్వణ సకల వేదాధ్యాయినీం కాశ్యావత్సారణే ధ్రువత్రయార్షే ప్రవరాణిత కాశ్యపసగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగణ సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం కశ్యప ప్రజాపతేః సంకల్పతనయాం కాశ్యపీం రేవతీ నక్షత్రే మీనరాసు జాతాయాం శ్రీ భూదేవి నామ్నీం ఇమాం కన్యాం వృణీద్వమే దాస్యామి కన్యాం కనక సంపన్నాం కనకాభరణైర్యుదాం దాస్యాం విష్ణవే తుభ్యం బ్రహ్మలోకం చికీర్ష్యాం సాలంకృతాం మాం సాధ్వీం సుశీలాయ సుమేధసే ప్రేతోహం ప్రేక్షామి సర్వకామ్యార్థసిద్ధయే విశ్వంభరా విశ్వరూపా సాద్గుణ్య సర్వదేవతా ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాపతి కన్యాదాన ముహూర్త సుముహూర్తోస్తి భవంతో మహాంతో గృహంతు సుముహూర్తోస్తు
तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अधः सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेदवत्सदा सौभाग्यमत्वै तत्तायाधास्तं विपरेतना श्रिये जातस्त्रिय आनिर्याय श्रियं वयोचरतृभ्यो ददाति श्रियं वसाना अमृतत्तमायन् भवन्ति सत्या समिधामिदद्रौ प्रजापतिस्त्वमगं राजा नमसृजत तन्त्रय वेद अन्वसृज्यन्त तान् हस्ते कुरुत अधः सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणसुमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु प्रजापतिस्त्वमगं राजा नमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अधः सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेदवस्तत सौभाग्यमत्वै दत्तायाधास्तं परेतना मेदिनी देवी वसुन्धरा स्यात्सुधा देवी वासवी ब्रह्मवटः पितॄणां श्रोत्रं चक्षुर्मणः भूदेव्यै नमः माङ्गल्यधारणसुमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु సంతోషించితివి నిన్ను చల్లగా పెండాడితివి సంతోషించితివి నిన్ను చల్లగా పెండాడితివి ఇంతటి వాడవైతివి ఏమనేమో నిన్నును ఇంతటి వాడవైతివి ఏమనేమో నిన్నును సంతోషించితివి నిన్ను చల్లగా పెండాడితివి సంతోషించితివి నిన్ను చల్లగా పెండాడితివి మురపైన జానడవు ఒక్కడవే ఇంతటికి గురి నీ వలపులైతే కోటాన కోటి మురపైన జానడవు ఒక్కడవే ఇంతటికి గురి నీ వలపులైతే కోటాన కోటి పరపుపై చూచితేను 16,000 దేవుళ్ళు పరపుపై చూచితేను 16,000 దేవుళ్ళు ఎరగవు నీ మహిమలు ఏమనేమో నిన్నును ఎరగము నీ మహిమలు ఏమనేమో నిన్నును సంతోషించితివి నిన్ను చల్లగా పెండాడితివి ఇంతటి వాడవైతివి ఏమనేమో నిన్నును సంతోషించితివి నిన్ను చల్లగా పెండాడితివి మొలసితేను కతెను పురమెక్కించుకొందు పిలిచి ఒకతెనెత్తి పెట్టుకొందువు మొలసితేను కతెను పురమెక్కించుకొందువు పిలిచి ఒకతెనెత్తి పెట్టుకొందువు తలుపు తెరచితేను దండనెల్లా కొల్లెత राजके स्वाहा तत्वायामि ब्रह्मणा वन्दमानस्ताशास्तेजमानो हविर्भिः अहेडमानो वर्णे हवोद्धर्षं समान आयुः प्रमोषि स्वाहा तन्नोऽग्ने वृणस्यद्वान् देवस्येडवयासीष्टाः यजुष्ठो वर्णितमस्सो जानो विश्वाद्वेषां प्रमुत्य स्वाहा अतन्नोऽग्ने मो भवति नेदुस्यास्यावसोऽव्यष्टौ अवयक्षणवर्णं राणो विहिमृडिगं सहोनेधि स्वाहा त्वमग्ने अयास्यासन् मनसा इतः अयासन् हव्यमुषे यानो देहि वे जग्गु स्वाहा ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुवः स्व स्वाहा ऐते नमः स्वाहा नमते नमः स्वाहा सरस्ते नमः स्वाहा
देवसवितः प्रासावीः ओम भवति विरोचमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होष्ये ऐतेन मनस्वा नुतेन मनस्वा स्वस्तेन मनस्वा देवसवितः प्रसवा इमां लाजान्त्यभिहार्य इमां लाजाना उपामे समृद्धिकरणान् मम तुभ्यन्त संवरणां सदग्निरणमुन्यतां यन्नार्बब्रूते अग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदोहिनागम्भेनोत्पद्यन्नस्य दुष्मेणोदस्ता अमृतागम् अनु विश्वावदत्वया वयं धारावदन्या इव अतिगाहे महिद्विषः इमां लाजानावपामे समृद्धिकरणान् मम तुभ्यन्त संवरणां सदग्निरणमुन्यतां यन्नार्युपब्रौते अग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदोषधेनागमृषेणोत्पर्जन्नस्य दुष्मेणोदस्था अमृतागम् अनु विश्वावदत्वया वयं धारावदन्या इव अतिगाहे महिद्विषः इमां लाजानावपामे समृद्धिकरणान् मम तुभ्यन्त संवरणां सदग्निरणमुन्यतां यन्नार्युपब्रूते अग्नौ लाजानावपन्ति दीर्घायुर्मस्तिरेपति रेधन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदोषधेनागुंसेनोत्पर्जन्यस्य सुष्मेणोदस्थामृतागुम् अनु विश्वावदत्वया वयं धारावदन्या इव अतिगाहे महिद्विषः ओम भू स्वाहा ओम भो स्वाहा ओम स्व स्वाहा ओम भूर्भो स्व स्वाहा ऐते नमः स्वाहा अनुमते नमः स्वाहा सरस्ते नमः स्वाहा देवसवितः प्रासावीः ओम भूर्भुवस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं अतो देवायति वैष्णवं होष्ये ऐतेन मन्यस्वा अनुमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितः प्रसवा ओम मतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तां स्वाहा इदं विष्णुचक्रमे त्रेधानि देवतं समूढमस्वागं श्रे स्वाहा रेणुवदावचक्रमे विष्णुर्गोपादाभ्यः वदो धर्मान् धारयन् स्वाहा विष्णोः कर्माणि पश्यतोः वृदान् पश्यसे इन्द्रस्यैजसखा स्वाहा तद्विष्णोः परं पदं सदा पश्यन् सूर्यः दिवि वचक्षरादक स्वाहा तद्विप्रासो वन्यवाजार्ध्रां दस्यन्ते विष्णोरित्परं पदक स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम स्व स्वाहा ओम भूर्भो स्व स्वाहा ऐतेन नमः स्वाहा अनुमतेन नमः स्वाहा सरस्तेन नमः स्वाहा देवसवितः प्रासावीः ओम भूति विरोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाफलसिद्धं पुरुष्टातन्त्रं करिष्ये ऐतेन मन्यस्वा अनुमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितः प्रसवा यदस्य कर्मणोत्तीरितं विद्यान्योन महाक्रम अग्निश्रेष्ठश्रद्धासतं करोतु स्वाहा अग्ने सृष्टकृते स्वता उदावत इति कामानागु समुद्रित्रे स्वाहा अग्ने स्वाहा अग्ने नादाय स्वाहा अग्ने नमते स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानादिष्टं देवतमुष्मै स्वाहा अग्ने सृष्टकृते स्वाहा वास्तुपते नमो वास्तुपते स्वाहा यन्मात्मनाम् इन्दाभूदग्निस्तत्पुनः जातवेदावच स्वाहा पुनरग्निश्चक्षुरात्मनेन्द्र बृहस्पतिः पुनर्मेश्वराजं चक्षात्मक्षः स्वाहा इष्टेभ्यः स्वाहा विशिष्टेभ्यः स्वाहा बेजन्दृष्टैः स्वाहा निष्कृत्यैः स्वाहा देवराध्यैः स्वाहा देवीभ्यः स्वाहा तनूभ्यः स्वाहा वृद्ध्यैः स्वाहा समृद्ध्यैः स्वाहा सर्वसमृद्ध्यैः स्वाहा आश्रावितमत्याश्रावितं वषट्कृतमतिनोक्तञ्चग्ने अतिरिक्तं कर्मणो यच्चेनमग्नः पर्वाणि प्रतिनेतिकल्पयन् स्वाहा कृता देवान् स्वाहा यथोऽस्य धीमहि स्वाहा सवितस्य तेजोमयि देहि स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे पाहि स्वाहा सोमस्य धीमहि चित्तं मे पाहि स्वाहा वायोर्धिमे प्राणान् मे पाहि स्वाहा ब्रह्मणो धीमे बुद्धिं मे पाहि स्वाहा सप्तदे अग्ने समित सप्तविश्वा सप्तर्षय सप्ताम प्रियाणि सप्तहोत्राः सप्तधात्वा यन्ति सप्तयोनिरावृण स्वाहा घृतेन स्वाहा अग्निर्भुक्तः स्वाहा वेदिर्भुक्तः स्वाहा द्योर्भुक्तः स्वाहा पृथ्वीभुक्तः स्वाहा ओषधवनस्पतिगन्धर्वा षष्ठभुक्तः स्वाहा अग्निर्जीर्णं वेदजीर्णं द्यौर्जीर्णं पृथ्वीजीर्णं ओषधवनस्पतिगन्धर्वा षष्ठजीर्णः स्वाहा सप्तते अग्ने समित सप्तविश्वा सप्तर्षय सप्ताम प्रियाणि सप्तहोत्राः सप्तधात्वा यन्ति सप्तयोनिरावृण स्वाहा घृतेन स्वाहा सुतदानं विद्वानुष्टप्ततेन पूर्णामाहुतिञ्च मनसा प्रजापतये स्वाहा अग्निस्त्रिपदो वेदिस्त्रिपदो द्यौस्त्रिपदो पृथ्वीस्त्रिपदो
ब्रह्माद्या श्रिप्यन्तां वषदं सुन्दरवासु श्रिप्यन्तां एदक्षप्रदा महाप्रदा महासाक्षिमसुप्यन्तां अजन्मग्रस्तान् उजन्मग्रस्ताः सत्यन्मग्रस्ताः देहिदप्रसाभिः पवित्रमसि पवित्रं मे भूयात् स्वः पूर्णमसि पूर्णं मे भूयात् स्वः तत्सन्मे भूयात् स्वः दक्षिणायां दिशाः पितरं मार्जन्तां बरीचां दिशा पुष्पं मार्जन्तां उदीचां दिशा भूर्देवनस्पतिं मार्जन्तां बुद्धायां पश्चिमतः परदीपुण्या उत्तरतः परदीपुण्या दक्षिणतः विष्णुसमसि पश्चिमतः विष्णुसमसि प्राच्यां विष्णु सदमसि सर्वान् समुष्य ग्रन्थिं विसृज्य अद्य प्रोक्ष आप्यायतमिति जुहोति आप्यायन्त्वामापपोषदेवमर्षदां प्रषदेश्च दिवं गच्छततो न रुष्टिमेरे स्वाहा शुद्ध्यन्तां देवसदनं शुद्ध्यन्तां देवसदनं भूतस्मादे लभते नित्यं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्भूतिः आदित्यत्र्यायुषं च देवानां त्र्यायुषं तन्मे अस्तु त्र्यायुषं दीर्घायुत्वाय बलाय शताय शतं च वर्षसे त्र्यायुषम् लभते नित्यं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्भूतिः आदित्यत्र्यायुषं त्र्यायुषं यद्देवानां त्र्यायुषं तन्मे अस्तु त्र्यायुषं दीर्घायुत्वाय बलाय शताय शतं च वर्षसे त्र्यायुषम् आपोष्टामयोपोष्टानुगुर्येदादना महेरणाय दिक्षते योपस्वदमहर्षस्तस्य बाध्यतेन कुशदीर्य मात्रः तस्मारं मापोष्टक्रियाय जन्मथा आपो जनयथा जनः दीर्घायुत्वाय बलाय शताय शतंजवर्षसे त्र्यायुषम् आपोषितां योभोस्थान उद्येदादना मेहरणाय दिक्षते योपस्वदमहर्षस्तस्य बाध्यतेन कुशदीर्य मात्रः तस्मारं मापोष्टक्रियाय आपो जनयथा जनः तेजस्वी भूयासं यत्यज्ञवर्चस्विनः वर्चस्वी भूयासं यत्यज्ञहरस्ते नास्मरस्ते भूयासं मयि मेधां मयि प्रजां मयि यज्ञतेजो दान मयि मेधां ब्रह्मणेन्मः सोमान्मः पुनः पादान् समर्पयामि ब्रह्मणेन्मः सोमान्मः यथास्थानं प्रवेशयामि यज्ञपुरुषाय नमः कायेन वाचा मनसेन्द्रियाध्यात्मना प्रतिस्वात् करोमि यत् सकलं परस्मै श्रीमन्नारायणाय समर्पयामि
తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టెడు చీరలు గట్టే పెండ్లి కూతురు. పెట్టెనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టెడు చీరలు గట్టే పెండ్లి కూతురు. గట్టిగా